कुछ लेके कर जोड़ेंगे। ओम विघ्नेश्वराय वरदाय तसोप्रियाय लंबोदराय सकलाय जगद्धिताय नागन्नाय श्रुतियगविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। भक्तार्तिनाशनवराय गणेश्वराय सर्वेश्वराय शुभदाय सुरेश्वराय विद्याधराय विकटाय च मानवाय भक्त प्रसन्न वरदाय नमो नमस्ते। नमस्ते ब्रह्मरूपाय विष्णुरूपाय ते नमः। नमस्ते रुद्ररूपाय ते रूपाय नमः। विश्वस्वरूपाय नमस्ते ब्रह्मचारिणे भक्तप्रियाय देवाय नमस्तोभ्यं विनायक। त्वां विघ्नशत्रुदलनेति च सुन्दरेति भक्तप्रियदेति सुखदेति फलप्रदेति विद्याप्रदे हरेति च यतोक्तवन्ते तेभ्यो गणेशवरदो भवनित्यमेव। त्ववैष्णवीरभक्ते येन वीर्या विश्वस्य बीजं परमासिमाया सम्मोहितं ते विप्रसमस्तमेतत् त्वं वै प्रसन्ना भूमि मुक्तिहेतु। ओम भूर्भुवः गणेशाम्बिकाभ्यां नमः। प्रार्थनापूर्वकं नमस्कारं समर्पयामि।